ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः సీదసాదనం. శ్రీ మహాగణాధిపతయే నమః. ప్రార్థనపూర్వక నమస్కారాన్ని సమర్పయామి. ఓం యశివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళ త్రయోత్వం స్మరణాత్వం సాం సర్వతో జయమంగళం. లాభస్తేషాం జయస్తేషాం క్రతస్తేషాం పరాభవ ఏషామిందీవరస్యామో హృదయస్థో జనార్దనః. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్రయంబకే దేవీ నారాయణి నమోస్తుతే. ఓం శుభే శోభనముహూర్తే ఆద్య బ్రహ్మణः ద్వితీయవరార్తే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోహ దక్షిణదిగ్భాగే శ్రీశైలస్య నైరుతిప్రదేశే కృష్ణాకావేర్యోः మధ్యప్రదేశే శ్రీమహానందీశ్వరస్వామిక్షేత్రే మహానందీశ్వరస్వామి సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారికచాంద్రమానేన స్వశ్రీ క్రోధినామ సంవత్సరే దక్షిణాయనే శరదృతౌ కార్తీకమాసే శుక్లపక్షే ద్వాదశమ్యాం ఋతౌ శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం విశేషనిష్ఠాయాం అస్యాం శుభదితౌ శ్రీమాన్ శ్రీమతః శ్రీమాన్ గోత్రోద్భవస్య ఆవుల గోత్రోద్భవస్య కంఠమనేని శ్రీనివాసనామధేయస్య ధర్మపత్నీ సమేతస్య అరుణకుమారినామత్యాः గర్భజాతాయ జాహ్నవినామధేయస్య సహకుటుంబస్య కోనకనోలగోత్రోద్భవస్య వేణుగోపాలరావు నామధేయస్య ధర్మపత్నీ సమేతస్య బాలస్వప్నకుమారినామత్యాः హాసిత్ నామధేయస్య అర్జున్ నామధేయస్య సహకుటుంబస్య గంధ్రోలగోత్రోద్భవస్య కిరణ్ కుమార్ నామధేయస్య ధర్మపత్నీ సమేతస్య శాంతి నామత్యాः లహరి చౌదరి నామధేయస్య సహకుటుంబస్య మామిళ్ళగోత్రోద్భవస్య రవిశంకర్ నామధేయస్య ధర్మపత్నీ సమేతస్య అంజనీ నామత్యాः శిశిర నామధేయస్య సహర్ష నామధేయస్య ఈతముక్కలగోత్రోద్భవస్య శ్రీనివాసరావు నామధేయస్య ధర్మపత్నీ సమేతస్య రామ హైమవతి నామత్యాः శ్రీదేవి నామధేయస్య మణిదీప్ నామధేయస్య సహకుటుంబస్య పైడిపాలగోత్రోద్భవస్య శ్రీనివాసరావు నామధేయస్య ధర్మపత్నీ సమేతస్య గాయత్రీ నామధేయస్య రాజ్యలక్ష్మి నామధేయస్య లోహిత్చంద్ర నామధేయస్య హరిచంద్ర నామధేయస్య సహకుటుంబస్య రేచర్లగోత్రోద్భవస్య శ్రీహర్ష నామధేయస్య స్వాతి నామధేయస్య శ్రీ శివాంశ నామధేయస్య శ్రీ ఆద్విక్ నామధేయస్య ఉపేంద్ర నామధేయస్య విజయలక్ష్మి నామధేయస్య సహకుటుంబస్య కశ్యపగోత్రోద్భవస్య హరీష్ మిశ్రనామధేయస్య సహకుటుంబస్య కొండట్లగోత్రోద్భవస్య ప్రభాకరెడ్నామధేయస్య ధర్మపత్నీ సమేతస్య మాధురీ నామత్యాः వెంకటమధుప్రతిక్రెడ్నామధేయస్య వెంకటమనుదీప్రెడ్నామధేయస్య సహకుటుంబస్య రేచర్లగోత్రోద్భవస్య శ్రీహర్షనామధేయస్య స్వాతి నామధేయస్య శ్రీ శివాంశనామధేయస్య శ్రీ ఆద్విక్ నామధేయస్య ఉపేంద్ర నామధేయస్య విజయలక్ష్మి నామధేయస్య సహకుటుంబస్య కుదల్లగోత్రోద్భవస్య సందీప్ నామధేయస్య ధర్మపత్నీ సమేతస్య శ్రీ సాయి లిఖితనామత్యాः సహకుటుంబస్య పమిడిపాలగోత్రోద్భవస్య ప్రసాద్ నామధేయ శ్రీనివాస ప్రసాద్ నామధేయస్య ధర్మపత్నీ సమేతస్య హిమబిందు నామధేయస్య అఖిల్ నామధేయస్య జ్యోష్ణా నామధేయస్య సాయి తరుణ్ నామధేయస్య దివ్యసుధ నామధేయస్య భారతీ నామధేయస్య సహకుటుంబస్య పోగునోలగోత్రోద్భవస్య కోటేశ్వరరావు నామధేయస్య ధర్మపత్నీ సమేతస్య శైలశ్రీదేవి నామధేయస్య హిమచౌధరి నామధేయస్య సహకుటుంబస్య రేచర్లగోత్రోద్భవస్య దిలీప్ నామధేయస్య మాధురీ నామధేయస్య రన్యా నామధేయస్య సుహాన్య నామధేయస్య సహకుటుంబస్య ధాన్యాలగోత్రోద్భవస్య అశ్విన్ కుమార్ నామధేయస్య ధర్మపత్నీ సమేతస్య ఆశా నామత్యాः ఈశ్వరదత్ నామధేయస్య శివన్నారాయణ నామధేయస్య కమలా నామధేయస్య సహకుటుంబస్య తడవత్రిగోత్రోద్భవస్య రమేష్ నామధేయస్య రమ్యా నామధేయస్య సాయి రిషిత్ నామధేయస్య సాయి రిత్వేక్ నామధేయస్య సహకుటుంబస్య వల్లెట్లగోత్రోద్భవస్య గణేష్ బాబు నామధేయస్య ధర్మపత్నీ సమేతస్య సరస్వతి నామత్యాः నందశౌరీష్ నామధేయస్య హిరణ్య నామధేయస్య చంచయ్య నామధేయస్య సహకుటుంబస్య ఎల్లుట్లగోత్రోద్భవస్య హరిదాస్ నామధేయస్య ధర్మపత్నీ సమేతస్య లక్ష్మీకాంతం నామధేయస్య సాయి చరణ్ నామధేయస్య సహకుటుంబస్య. कुरिनपालगोत्रोद्भवस्य किलारि वेङ्कटशिवकृष्णनामधेयस्य धर्मपत्नी समेतस्य भव्या नामत्याः वेदांशनामधेयस्य वेङ्कटरावनामधेयस्य रमादेवीनामधेयस्य सहकुटुम्बस्य रामनोलगोत्रोद्भवस्य वेङ्कटरावनामधेयस्य धर्मपत्नी समेतस्य श्रावणी नामत्याः प्रणवीनामधेयस्य गीतांशुनामधेयस्य सहकुटुम्बस्य दनियालगोत्रोद्भवस्य मोहनसायिकृष्णनामधेयस्य धर्मपत्नी समेतस्य ऋषिता नामत्याः चार्विक् सायिनामधेयस्य धनिषिका सायिनामधेयस्य सहकुटुम्बस्य सायि गोत्रोद्भवस्य कुण्डरमेश नामधेयस्य धर्मपत्नी समेतस्य स्वरूपनामत्याः मनीषनामधेयस्य सायि निखिल नामधेयस्य सहकुटुम्बस्य कुरदनोलगोत्रोद्भवस्य श्रीनाथ रेड् नामधेयस्य धर्मपत्नी समेतस्य श्रीप्रियनामत्याः सायि दार्शिकनामधेयस्य रामकृष्णमनामधेयस्य सहकुटुम्बस्य पालकुलगोत्रोद्भवस्य उमा महेश्वरिनामधेयस्य धर्मपत्नी समेतस्य स्वर्णलतनामत्याः मधुसूदन रेड्नामधेयस्य अभिराम रेड्नामधेयस्य सहकुटुम्बस्य कानुगाकुलगोत्रोद्भवस्य हनुमन्त रेड्नामधेयस्य धर्मपत्नी समेतस्य शान्तिनामत्याः पवित्रनामधेयस्य नागपवन्कुमार रेड्नामधेयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य मल्लिकार्जुन रेड्नामधेयस्य नागमणिनामत्याः बालशिवसायिनामधेयस्य सहकुटुम्बस्य पच्चिपालगोत्रोद्भवस्य श्रीनाथ रेड्नामधेयस्य धर्मपत्नी समेतस्य अनिता नामत्याः हरीश नामधेयस्य निमीलिकनामधेयस्य मोनित नामधेयस्य सहकुटुम्बस्य रायपल्लगोत्रोद्भवस्य लक्ष्मणराव नामधेयस्य धर्मपत्नी समेतस्य कृष्णवेणी नामत्याः सुष्मा नामधेयस्य सहकुटुम्बस्य नाभिल्लगोत्रोद्भवस्य बादम् उमामहेश्वरराव नामधेयस्य धर्मपत्नी समेतस्य कल्पनादेवी नामत्याः केशवकृष्णसायिराम बाबु नामधेयस्य रूपाम्बिकनामधेयस्य सहकुटुम्बस्य जम्मिकुलगोत्रोद्भवस्य सुरेश रेड्नामधेयस्य धर्मपत्नी समेतस्य सुमलतनामत्याः वर्षितनामधेयस्य हर्षित रेड्नामधेयस्य सहकुटुम्बस्य काश्यपरशुगोत्रोद्भवस्य सिरिगिरि लोकेशनामधेयस्य धर्मपत्नी समेतस्य कवितानामत्याः सहकुटुम्बस्य भारद्वासऋषिगोत्रोद्भवस्य शिवराजनामधेयस्य धर्मपत्नी समेतस्य विजयश्रीनामत्याः वीरशिवशङ्करनामधेयस्य आदित्यनामधेयस्य सहकुटुम्बस्य नागेश्वरगोत्रोद्भवस्य प्रसन्नरेड्नामधेयस्य धर्मपत्नी समेतस्य कान्तीनामत्याः नित्विक्नामधेयस्य ज्योतिकुमारिनामधेयस्य सहकुटुम्बस्य वेलुपुलगोत्रोद्भवस्य जगदीश्वरिनामधेयस्य धर्मपत्नी समेतस्य सिन्धुजनामत्याः सहकुटुम्बस्य इणकुलगोत्रोद्भवस्य फणिराजनामधेयस्य धर्मपत्नी समेतस्य परमीलम्मनामत्याः सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य सुदर्शननामधेयस्य धर्मपत्नी समेतस्य चन्द्रकलनामत्याः रोहितनामधेयस्य साहित्यनामधेयस्य सहकुटुम्बस्य मूलकुलगोत्रोद्भवस्य सुब्बरामय्यनामधेयस्य धर्मपत्नी समेतस्य सुब्बरामय्यनामधेयस्य आदित्यनामधेयस्य नागरिकनामधेयस्य चन्द्रहंसिकनामधेयस्य सहकुटुम्बस्य उभयमन्यकुलगोत्रोद्भवस्य रामप्रसादनामधेयस्य धर्मपत्नी समेतस्य वसन्तकुमारिनामत्याः राजेशकुमारनामधेयस्य स्रवन्तिनामधेयस्य ऋत्विक्नामधेयस्य ऋषिका नामधेयस्य सहकुटुम्बस्य वस्त्रकुलगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य भार्गविनामधेयस्य शुभनसायिनामधेयस्य लक्ष्मीकिशन्नामधेयस्य सहकुटुम्बस्य पानोलगोत्रोद्भवस्य अनिलकुमारिनामधेयस्य धर्मपत्नी समेतस्य श्रीदेवीनामत्याः कात्यायिनामधेयस्य सहकुटुम्बस्य मधुबोधनगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य धर्मपत्नी समेतस्य पुण्येश्वरनामत्याः सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नी समेतस्य श्रीलतनामत्याः सायि दीक्षितनामधेयस्य नागहिमबिन्दुनामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य वेङ्कटलक्ष्मीनामधेयस्य वीरभद्रारेड्नामधेयस्य भद्रकालीदेवीनामधेयस्य सहकुटुम्बस्य कञ्चर्लगोत्रोद्भवस्य जगन्मोहनरावनामधेयस्य धर्मपत्नी समेतस्य भूलक्ष्मीनामत्याः यशवन्तनामधेयस्य मौनिकनामधेयस्य शिरोरत्नमनामधेयस्य सहकुटुम्बस्य मारुट्लगोत्रोद्भवस्य वीरभद्रस्वामिनामधेयस्य धर्मपत्नी समेतस्य तेजस्विनामत्याः शिवरुद्रांशनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नी समेतस्य सुजातनामत्याः भारद्वाजगोत्रोद्भवस्य श्रीधरशर्मनामधेयस्य धर्मपत्नी समेतस्य मधुलक्ष्मीनामत्याः श्रीनिकेतनामधेयस्य भारद्वाजशर्मनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य सोमनाथशर्मनामधेयस्य धर्मपत्नी धर्मपत्नी समेतस्य विजयश्रीनामधेयस्य कामेश्वरीदेवी नामत्याः सह कुटुम्बस्य भारद्वाजगोत्रोद्भवस्य गोपालकृष्णमूर्तिनामधेयस्य धर्मपत्नी समेतस्य पद्मावतिनामत्याः वेङ्कटसाई अम्बरीषनामधेयस्य कामेश्वरनामधेयस्य पद्मावतिनामधेयस्य वेङ्कटसाई अनिरुद्धनामधेयस्य सह कुटुम्बस्य मरिकुलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्नी समेतस्य ज्योतिनामत्याः हरिहरकुमारनामधेयस्य हरिगीत अमृतवर्षिणामधेयस्य हरिचरितनामत्याः नागम्मनामधेयस्य सह कुटुम्बस्य नार्पुलगोत्रोद्भवस्य वेङ्कटरेड्डिनामधेयस्य धर्मपत्नी समेतस्य सरलारेड्डिनामत्याः महेन्द्ररेड्डिनामधेयस्य मदनगोपालरेड्डिनामधेयस्य सह कुटुम्बस्य जम्मिगोत्रोद्भवस्य सुब्रह्मण्यं नामधेयस्य धर्मपत्नी समेतस्य इन्दिरानामत्याः सतीशनामधेयस्य पूजानामधेयस्य सह कुटुम्बस्य विष्णुगोत्रोद्भवस्य वेङ्कटरविकान्तनामधेयस्य धर्मपत्नी समेतस्य श्रावणदीप्तिनामत्याः सह कुटुम्बस्य पैडिपल्लिगोत्रोद्भवस्य वेङ्कटचलपतिनामधेयस्य धर्मपत्नी समेतस्य प्रेमानामत्याः लहरीनामधेयस्य नरसिंहनायुडुनामधेयस्य सह कुटुम्बस्य ताटिकोल्लगोत्रोद्भवस्य लक्ष्मणरेड्डिनामधेयस्य धर्मपत्नी समेतस्य अरुणानामत्याः सौम्यानामधेयस्य वीरशङ्कररेड्डिनामधेयस्य सह कुटुम्बस्य वेल्पुलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीदेवीनामत्याः कल्याणश्रीनिवासनामधेयस्य हारिकानामधेयस्य निवासनामधेयस्य जनार्दन्नामधेयस्य वाणीनामधेयस्य सह कुटुम्बस्य पमिडिपल्लगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य धर्मपत्नी समेतस्य भारतीनामत्याः श्रीकान्तरेड्डिनामधेयस्य धर्मपत्नी समेतस्य चरितारेड्डिनामधेयस्य ईशारेड्डिनामधेयस्य सह कुटुम्बस्य जमदग्निगोत्रोद्भवस्य कोटेश्वरनामधेयस्य धर्मपत्नी समेतस्य अम्बुजानामत्याः सत्यसिंहनामधेयस्य सह कुटुम्बस्य पुट्नोलगोत्रोद्भवस्य श्रीकान्तरेड्डिनामधेयस्य धर्मपत्नी समेतस्य लहरीनामत्याः श्रीहितरेड्डिनामधेयस्य ऋतिहारेड्डिनामधेयस्य सह कुटुम्बस्य यगराजुलगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्नी समेतस्य सुलोचनानामत्याः जयचन्द्रनामधेयस्य लहरीनामधेयस्य सह कुटुम्बस्य पल्लवुलगोत्रोद्भवस्य मनोहरनामधेयस्य धर्मपत्नी समेतस्य गायत्रीनामत्याः मेधा साई श्रीनामधेयस्य शौर्यन् विक्रान्तनामधेयस्य सह कुटुम्बस्य यलिशट्लगोत्रोद्भवस्य वेङ्कटसुब्बय्यनामधेयस्य धर्मपत्नी समेतस्य प्रभावतमनामत्याः सुरन्कुमारनामधेयस्य सह कुटुम्बस्य रेचर्लगोत्रोद्भवस्य सीतारामचौधरीनामधेयस्य धर्मपत्नी समेतस्य शैलजनामत्याः वेङ्कटेशनामधेयस्य अनुषानामधेयस्य सह कुटुम्बस्य विप्रलगोत्रोद्भवस्य वेणुकुमारनामधेयस्य धर्मपत्नी समेतस्य सुमिता चौधरीनामधेयस्य अनुदीपनामधेयस्य शान्तिनामधेयस्य मनुदीपनामधेयस्य मृदुलनामधेयस्य श्रीकृष्णसायिनामधेयस्य रमादेवीनामधेयस्य सह कुटुम्बस्य सुवर्णसगोत्रोद्भवस्य लीलावतम्मनामधेयस्य प्रवीणकुमारनामधेयस्य रञ्जित्कुमारनामधेयस्य सन्ध्याराणिनामधेयस्य ज्ञानश्रेणिकनामधेयस्य सह कुटुम्बस्य शनिगपुलगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्नी समेतस्य ईश्वरमनामत्याः लहरीनामधेयस्य पवनकुमारनामधेयस्य गौरीप्रियनामधेयस्य कुमारीनामधेयस्य सह कुटुम्बस्य मुदुगोटिगोत्रोद्भवस्य नागार्जुनरेड्डिनामधेयस्य धर्मपत्नी समेतस्य शिवगौरीनामत्याः ईश्वरनामधेयस्य उदय श्रीनिवासरेड्डिनामधेयस्य सह कुटुम्बस्य कपिलमहर्षिगोत्रोद्भवस्य शशिकुमाररावनामधेयस्य धर्मपत्नी समेतस्य मञ्जुलनामत्याः खाद्रि शिवानिनामत्याः जयरामरावनामधेयस्य सह कुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य रामचन्द्रप्रसादनामधेयस्य धर्मपत्नी समेतस्य श्रीविजयलक्ष्मीनामत्याः कौशिकगोत्रोद्भवस्य गोविन्दगौडनामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मीनामत्याः श्रीलक्ष्मी हेमन्तनामधेयस्य श्रीलक्ष्मी हेमन्त कुमार गौडनामधेयस्य सह कुटुम्बस्य उज्ज्वलगोत्रोद्भवस्य लक्ष्मीनारायणनामधेयस्य धर्मपत्नी समेतस्य सरस्वतीनामत्याः पराशरगोत्रोद्भवस्य नागराजुनामधेयस्य ललितमनामत्याः विष्णुचरण्नामधेयस्य सह कुटुम्बस्य श्रीलकुलगोत्रोद्भवस्य नागवीराञ्जनेयनामधेयस्य धर्मपत्नी समेतस्य दीपावाणीनामत्याः साईचरण्नामधेयस्य लक्ष्मीरोहितनामधेयस्य सह कुटुम्बस्य काश्यपसगोत्रोद्भवस्य श्रीकान्तशर्मनामधेयस्य धर्मपत्नी समेतस्य पद्मलतनामत्याः श्यामलादेवीनामधेयस्य आनन्द आश्रितनामधेयस्य सह कुटुम्बस्य कौण्डिनिसगोत्रोद्भवस्य लक्ष्मीनरसिंहरावनामधेयस्य धर्मपत्नी समेतस्य शैलजनामत्याः प्रशान्तनामधेयस्य अभिनवनामधेयस्य सह कुटुम्बस्य सुवर्णसगोत्रोद्भवस्य अमूल्यचरन्नामधेयस्य धर्मपत्नी समेतस्य हिमबिन्दुनामत्याः साई भावननामधेयस्य साई कल्याणनामधेयस्य सहकुटुम्बस्य लोहितसगोत्रोद्भवस्य वेङ्कटसत्यनारायणनामधेयस्य धर्मपत्नी समेतस्य रमाकुमारनामत्याः नागवेङ्कटश्रीतेजनामधेयस्य भास्करललितश्रीविद्यनामधेयस्य सहकुटुम्बस्य वार्दूलसगोत्रोद्भवस्य रामकृष्णनामधेयस्य धर्मपत्नी समेतस्य श्रीदेवीनामत्याः लक्ष्मीमानसनामधेयस्य ललितमनोज्ञनामधेयस्य सहकुटुम्बस्य सिरिसिल्लगोत्रोद्भवस्य कन्नयसिट्नामधेयस्य धर्मपत्नी समेतस्य कमलमनामत्याः अर्जुनकुमारनामधेयस्य निखितानामधेयस्य श्रीहान्नामधेयस्य धृतीनामधेयस्य सहकुटुम्बस्य इक्ष्वाकुलगोत्रोद्भवस्य राजशेखरनामधेयस्य धर्मपत्नी समेतस्य सुरेखनामत्याः नितीशनामधेयस्य सहकुटुम्बस्य आर्केलगोत्रोद्भवस्य मोहनरेड्नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मीनामत्याः श्रीरामुलरेड्नामधेयस्य हर्षप्रियनामधेयस्य सहकुटुम्बस्य दूलालगोत्रोद्भवस्य सुधाकरनामधेयस्य धर्मपत्नी समेतस्य भारतीनामत्याः सहकुटुम्बस्य नागेश्वरगोत्रोद्भवस्य तविटिराजुनामधेयस्य धर्मपत्नी समेतस्य शारदानामत्याः सहकुटुम्बस्य चटल्लगोत्रोद्भवस्य नागेश्वरनामधेयस्य धर्मपत्नी समेतस्य मोहिनीनामत्याः सुभाषनामधेयस्य चन्द्रभाग्यश्रीनामधेयस्य सहकुटुम्बस्य वारणोलगोत्रोद्भवस्य दामोदरचौधरनामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीनामत्याः गोकुलचौधरनामधेयस्य लोहितचौधरनामधेयस्य सहकुटुम्बस्य पुलिगोलगोत्रोद्भवस्य मल्लेश्वरिनामधेयस्य धर्मपत्नी समेतस्य सुब्बायम्मनामत्याः उमादेवीनामधेयस्य नरेन्द्ररेड्नामधेयस्य दीप्तिरेड्नामधेयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य सुन्दरराजन् रामकृष्णनामधेयस्य धर्मपत्नी समेतस्य प्रणयी रामकृष्णनामधेयस्य प्रतिमा राजन्नामधेयस्य सहकुटुम्बस्य एन्नोल्लगोत्रोद्भवस्य प्रसादरेड्नामधेयस्य धर्मपत्नी समेतस्य स्वप्ना माधुरीनामत्याः वेङ्कटकार्तिक्नामधेयस्य पूर्वांशनामधेयस्य वेङ्कटकियान्सरेड्नामधेयस्य सहकुटुम्बस्य यलशेट्लगोत्रोद्भवस्य राघवेन्द्रनामधेयस्य धर्मपत्नी समेतस्य हिमबिन्दुनामत्याः श्रीकरनामधेयस्य वर्षिक्तनामधेयस्य सहकुटुम्बस्य यलिशेट्लगोत्रोद्भवस्य नरेशकुमारनामधेयस्य धर्मपत्नी समेतस्य भाग्यलक्ष्मीनामत्याः अखिलनामधेयस्य भावरनामधेयस्य अक्षोघ्नामधेयस्य वंशीकृष्णनामधेयस्य भव्यदर्शननामधेयस्य सहकुटुम्बस्य विनिषट्लगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य धर्मपत्नी समेतस्य चन्द्रकलनामत्याः विजयभास्करनामधेयस्य प्रदीपकुमारनामधेयस्य किशोरकुमारनामधेयस्य सहकुटुम्बस्य ऐनकुलगोत्रोद्भवस्य रामाञ्जनेयनामधेयस्य हरिकान्तनामधेयस्य कल्याणिनामधेयस्य सहस्रनामधेयस्य श्रीनिधिनामधेयस्य जोशिकनामधेयस्य सहकुटुम्बस्य नाबिल्लगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य रवीन्द्रनामधेयस्य सायिलक्ष्मीनामधेयस्य चरिष्मानामधेयस्य सुगन्धनामधेयस्य सहकुटुम्बस्य जमदग्निगोत्रोद्भवस्य सायिकृष्णप्रह्लादनामधेयस्य शैलजनामत्याः सहकुटुम्बस्य नगुल्लगोत्रोद्भवस्य चन्नारेड्नामधेयस्य धर्मपत्नी समेतस्य परितारेड्नामधेयस्य गगनरेड्नामधेयस्य श्रेयारेड्नामधेयस्य सहकुटुम्बस्य गौतमीमहर्षिगोत्रोद्भवस्य श्रीरामचन्द्रमारुतिप्रसादनामधेयस्य धर्मपत्नी समेतस्य उषाराणिनामत्याः बृन्दा विवेकनामधेयस्य साधनकृष्णनामधेयस्य सहकुटुम्बस्य। पेण्लिकुलगोत्रोद्भवस्य वीरस्वामिनामधेयस्य धर्मपत्नी समेतस्य नागलक्ष्मीदेवीनामत्याः कृष्णमूर्तिनामधेयस्य लक्ष्मीवारिनामधेयस्य प्रणीतनामधेयस्य षण्मुखनामधेयस्य सहकुटुम्बस्य पडिगशिलगोत्रोद्भवस्य कृष्णयनामधेयस्य सत्यनारायणनामधेयस्य कृष्णवेणिनामधेयस्य राघवेन्द्रनामधेयस्य लतानामधेयस्य अस्मितनामधेयस्य मणिकण्ठनामधेयस्य श्रीनिवासनामधेयस्य लहरीनामधेयस्य ऋषिकानामधेयस्य राकेशनामधेयस्य सहकुटुम्बस्य नाविल्लगोत्रोद्भवस्य जानकमनामत्याः गिरिशङ्करनामधेयस्य माधवीनामत्याः अखिलनामधेयस्य पूजानामधेयस्य सहकुटुम्बस्य गवलोलगोत्रोद्भवस्य रविनामधेयस्य धर्मपत्नी समेतस्य अनुराधनामत्याः हंसवाहिनीनामधेयस्य निहारिकनामत्याः अखिलेशनामधेयस्य सहकुटुम्बस्य कुणगशिलगोत्रोद्भवस्य किशोरनामधेयस्य धर्मपत्नी समेतस्य लावण्यनामत्याः सहकुटुम्बस्य सिरिसिलगोत्रोद्भवस्य रघुरामनामधेयस्य धर्मपत्नी समेतस्य वनितानामत्याः विशालनामधेयस्य विनुतानामधेयस्य अखिलनामधेयस्य तरुणनामधेयस्य सहकुटुम्बस्य सिरिसिल्लगोत्रोद्भवस्य ईश्वरय्यनामधेयस्य धर्मपत्नी समेतस्य सरितानामत्याः सिन्धुनामधेयस्य रोजानामधेयस्य रितेशनामधेयस्य विनीतनामधेयस्य सहकुटुम्बस्य। गोरिंटाकु गोत्रोद्भवस्य आनंदकुमार नामधेयस्य धर्मपत्नी समेतस्य कविता नामत्याः शिवकुमार नामधेयस्य मीनाक्षी नामधेयस्य अजित कुमार नामधेयस्य लक्ष्मम्म नामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य रघन्न नामधेयस्य धर्मपत्नी समेतस्य शेषम्म नामत्याः अशोक नामधेयस्य वनिता नामधेयस्य ईरन् नामधेयस्य श्रीधर नामधेयस्य सहकुटुम्बस्य चिरुकनोलगोत्रोद्भवस्य अक्किनेनि जनार्दन राव नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मी नामत्याः वेंकट शिवफणींद्र नामधेयस्य मणिदीपिक नामधेयस्य ईशान साई नामधेयस्य सहकुटुम्बस्य उल्लुट्लगोत्रोद्भवस्य नागचैतन्य नामधेयस्य धर्मपत्नी समेतस्य मणिवर्षित नामधेयस्य सहकुटुम्बस्य उल्लुट्लगोत्रोद्भवस्य नागभूषणराव नामधेयस्य धर्मपत्नी समेतस्य नागमणि नामत्याः हरीश नामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य वेंकटरमण नामधेयस्य धर्मपत्नी समेतस्य कलावति नामत्याः वेदहर्षित नामधेयस्य मोक्षित नामधेयस्य सहकुटुम्बस्य पादुनलगोत्रोद्भवस्य नागिरिड् नामधेयस्य धर्मपत्नी समेतस्य वेंकटलक्ष्मण नामधेयस्य शिवनागिरिड् नामधेयस्य शशिधर नामधेयस्य रामनाथ रेड् नामधेयस्य सहकुटुम्बस्य शकुनालगोत्रोद्भवस्य लक्ष्मीमोहन रेड् नामधेयस्य धर्मपत्नी समेतस्य गंगा भवानी नामत्याः अरुण साई नामधेयस्य गिनेश रेड् नामधेयस्य साई गिरीश रेड् नामधेयस्य शर्या रेड् नामधेयस्य सहकुटुम्बस्य वेण्णलगोत्रोद्भवस्य वेंकटप्रकाश रेड् नामधेयस्य धर्मपत्नी समेतस्य महेश्वर नामत्याः ज्ञान साई रेड् नामधेयस्य शशांत रेड् नामधेयस्य सहकुटुम्बस्य श्रीविल्लगोत्रोद्भवस्य शिवराम रेड् नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीदेवी नामत्याः सुब्बारेड्डी नामधेयस्य शिवज्योति नामधेयस्य शंकर रेड् नामधेयस्य अजय रेड् नामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य वेंकटनारायण रेड् नामधेयस्य धर्मपत्नी समेतस्य पुल्लम्म नामत्याः रघुराम रेड् नामधेयस्य तुलसम्म नामधेयस्य सहकुटुम्बस्य तपिकचक्कलगोत्रोद्भवस्य रामांजनेय रेड् नामधेयस्य धर्मपत्नी समेतस्य शकुन्तलम्म नामत्याः कृष्णवंशी रेड् नामधेयस्य सहकुटुम्बस्य हरिकलगोत्रोद्भवस्य राजशेखर रेड् नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मी नामत्याः कल्याण कुमार रेड् नामधेयस्य सहकुटुम्बस्य मुद्दुटुंगरगोत्रोद्भवस्य वेंकटराम रेड् नामधेयस्य धर्मपत्नी समेतस्य अमृतलक्ष्मीनामत्याः लिखित रेड् नामधेयस्य सहकुटुम्बस्य जण्ड्यामलगोत्रोद्भवस्य वेंकटशिवा रेड् नामधेयस्य धर्मपत्नी समेतस्य वरलक्ष्मीनामत्याः वेंकटरोहित रेड् नामधेयस्य कृष्णा रेड् नामधेयस्य सहकुटुम्बस्य पगडालगोत्रोद्भवस्य वीरराघव रेड् नामधेयस्य धर्मपत्नी समेतस्य सुवर्णम्मनामत्याः सहकुटुम्बस्य काशीगोत्रोद्भवस्य बालय्य नामधेयस्य धर्मपत्नी समेतस्य वेंकटलक्ष्मीनामत्याः अनन्यपूजितनामधेयस्य सुशांत नामधेयस्य सहकुटुम्बस्य कानुगलगोत्रोद्भवस्य विशाल नामधेयस्य दीपा नामधेयस्य चंद्रशेखर नामधेयस्य सहकुटुम्बस्य मोदलगोत्रोद्भवस्य प्रवीण नामधेयस्य धर्मपत्नी समेतस्य दिव्या नामत्याः तनिष्क नामधेयस्य खुशी नामधेयस्य सहकुटुम्बस्य जमदग्निगोत्रोद्भवस्य गौरम नामधेयस्य सहकुटुम्बस्य दशमेल्लगोत्रोद्भवस्य शिवराम रेड् नामधेयस्य धर्मपत्नी समेतस्य उमादेवी नामत्याः जोषित रेड् नामधेयस्य आश्रित नामधेयस्य भारती नामधेयस्य पुल्ला रेड् नामधेयस्य नागलक्ष्मण नामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य सुरेश नामधेयस्य धर्मपत्नी समेतस्य सविता नामत्याः प्रगति नामधेयस्य जाह्नवी नामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य शिवभास्करराव नामधेयस्य धर्मपत्नी समेतस्य यामिनी सौन्दर्य नामधेयस्य मितुल वेंकटसाई नामधेयस्य रश्मित वेंकटसाई नामधेयस्य सहकुटुम्बस्य भारद्वाजसगोत्रोद्भवस्य श्रीकांत नामधेयस्य धर्मपत्नी समेतस्य दीपिका नामत्याः श्रीयांश नामधेयस्य श्रीवल्ली नामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य मुकेश घटक नामधेयस्य अमित देव नामधेयस्य सहकुटुम्बस्य विपपुलगोत्रोद्भवस्य नवीन नामधेयस्य सहकुटुम्बस्य श्रीरामगोत्रोद्भवस्य सत्यरमेश नामधेयस्य धर्मपत्नी समेतस्य श्रीलक्ष्मी नामत्याः सहकुटुम्बस्य मुप्पाळगोत्रोद्भवस्य पुल्लाराव नामधेयस्य धर्मपत्नी समेतस्य नव्यज्योति नामधेयस्य प्रणय नामधेयस्य शान्विक नामधेयस्य सहकुटुम्बस्य बुडगनोलगोत्रोद्भवस्य नागार्जुन नामधेयस्य धर्मपत्नी समेतस्य सुमना नामत्याः विख्यात रेड् नामधेयस्य श्रेयांस रेड् नामधेयस्य सहकुटुम्बस्य मल्लालवारि गोत्रोद्भवस्य वेंकटगृहलक्ष्मी नामधेयस्य लक्ष्मण रेड् नामधेयस्य सहकुटुम्बस्य गौतमसगोत्रोद्भवस्य अशोक कुमार नामधेयस्य धर्मपत्नी समेतस्य उमादेवी नामत्याः अभिषेक नामधेयस्य आश्रित नामधेयस्य सरलम नामधेयस्य सहकुटुम्बस्य करिमादगोत्रोद्भवस्य तिरुपति रेड् नामधेयस्य धर्मपत्नी समेतस्य मंजुल नामत्याः सहकुटुम्बस्य विनिगण्लगोत्रोद्भवस्य रवीन्द्रनाथ रेड् नामधेयस्य धर्मपत्नी समेतस्य पद्मज नामत्याः शिवप्रीतम रेड् नामधेयस्य सहकुटुम्बस्य नन्दिवाहनगोत्रोद्भवस्य सूर्यशेष नागिरेड्। नागिरेड् धर्मपत्नी समेतस्य सुलोचनम्म नामत्याः शिवशंकर नामधेयस्य सुमलत नामधेयस्य नैनिका नामधेयस्य सहकुटुम्बस्य श्रीनिवासगोत्रोद्भवस्य मोहनकृष्ण नामधेयस्य धर्मपत्नी समेतस्य सिन्धूर नामत्याः सहकुटुम्बस्य पडिगशिलगोत्रोद्भवस्य मदन वेणुगोपाल नामधेयस्य धर्मपत्नी समेतस्य पद्मजनामत्याः ऐश्वर्यनामधेयस्य सहकुटुम्बस्य आर्यकिलगोत्रोद्भवस्य शिवरामरेड् धर्मपत्नी समेतस्य भुवनेश्वरी देवी नामत्याः गौतम रेड् नामधेयस्य हिमजश्रीनामधेयस्य सहकुटुम्बस्य बागल्लुगोत्रोद्भवस्य अनिल कुमार रेड् नामधेयस्य धर्मपत्नी समेतस्य सुरेख रेड् नामधेयस्य नरेश कुमार रेड् नामधेयस्य अगस्त्य रेड् नामधेयस्य सहकुटुम्बस्य परशालगोत्रोद्भवस्य जगदीश्वरराव नामधेयस्य धर्मपत्नी समेतस्य सरोजनामत्याः शिवानन्दनामधेयस्य ज्योत्स्ना नामधेयस्य सहकुटुम्बस्य। पुनगशिलगोत्रोद्भवस्य श्रीधर नामधेयस्य धर्मपत्नी समेतस्य हरिता नामत्याः ऋतिका नामधेयस्य ऋत्विक् नामधेयस्य सहकुटुम्बस्य रामाञ्जनेय गोत्रोद्भवस्य आदिनारायण नामधेयस्य धर्मपत्नी समेतस्य यल्लम्म नामत्याः महेश कुमार नामधेयस्य कल्याणि नामधेयस्य अनिकेत नामधेयस्य सहकुटुम्बस्य काशी गोत्रोद्भवस्य पुरोहित गोपीनाथ नामधेयस्य धर्मपत्नी समेतस्य किरण्मयी भवानी नामधेयस्य सहकुटुम्बस्य गुरजाल गोत्रोद्भवस्य मल्लारेड् नामधेयस्य धर्मपत्नी समेतस्य अरुणकुमारी नामत्याः श्रीकांत रेड् नामधेयस्य श्रीनिहारिक नामधेयस्य सात्विक साई रेड् नामधेयस्य सहकुटुम्बस्य मासान्तकुलगोत्रोद्भवस्य रामलिङ्गय्य नामधेयस्य धर्मपत्नी समेतस्य सुनीत नामत्याः मेघना नामधेयस्य प्रणित नामधेयस्य कृष्णमूर्ति नामधेयस्य लक्ष्मीदेवी नामधेयस्य सत्यनारायण नामधेयस्य शरच्चन्द्र नामधेयस्य सावित्रम नामधेयस्य सहकुटुम्बस्य वडिस्सगोत्रोद्भवस्य जादव लक्ष्मी नामधेयस्य साई कुमार नामधेयस्य रजनी नामधेयस्य देवांश नामधेयस्य वीरांश रुद्रा नामधेयस्य सूर्यकुमार नामधेयस्य शिरीष नामधेयस्य सहकुटुम्बस्य राथोड् गोत्रोद्भवस्य देवसोत्स्तुका नामधेयस्य ललिता नामत्याः श्रीकांत नामधेयस्य विश्वकांत नामधेयस्य सहकुटुम्बस्य विंध्यामरगोत्रोद्भवस्य वेंकटरामय्य नामधेयस्य धर्मपत्नी समेतस्य अनुराधिक नामधेयस्य जाह्नवी नामधेयस्य सेतु अभिराम नामधेयस्य सहकुटुम्बस्य जनकुलगोत्रोद्भवस्य रोहित नामधेयस्य धर्मपत्नी समेतस्य दिव्या नामत्याः प्रियांशी नामधेयस्य सहकुटुम्बस्य मण्डकुलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मी नामधेयस्य श्रवणकुमार नामधेयस्य लक्ष्मी श्वेतनामधेयस्य सहकुटुम्बस्य संपंगिगोत्रोद्भवस्य रामसुब्बय्य नामधेयस्य धर्मपत्नी समेतस्य रमादेवी नामत्याः नागिनी सिद्धार्थ नामधेयस्य नागगौतम नामधेयस्य सहकुटुम्बस्य विष्णुगोत्रोद्भवस्य निमलय्य नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीदेवी नामत्याः रंगमुरलीकृष्ण नामधेयस्य रंगवंशीकृष्ण नामधेयस्य सहकुटुम्बस्य आरिकोल्लगोत्रोद्भवस्य शिवनागिरेड् नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीराज्यं नामधेयस्य चामुण्डेश्वर नामधेयस्य शिवदुर्गा प्रसादरेड् नामधेयस्य नागिरेड् नामधेयस्य आदिलक्ष्मी नामधेयस्य सहकुटुम्बस्य वसन्तजनकुलगोत्रोद्भवस्य वेङ्कटकोण्डारेड् नामधेयस्य धर्मपत्नी समेतस्य राजेश्वर नामत्याः सुरेन्द्रनाथरेड् नामधेयस्य लक्ष्मीदेवम नामधेयस्य सहकुटुम्बस्य वामनपालगोत्रोद्भवस्य सत्यनारायण रेड् नामधेयस्य धर्मपत्नी समेतस्य माधवी नामत्याः लिखिता नामत्याः स्रवन्ति नामधेयस्य सहकुटुम्बस्य वामनपालगोत्रोद्भवस्य वेङ्कटरेड् नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मी नामत्याः वीरवेङ्कट अभिषेक रेड् नामधेयस्य सहकुटुम्बस्य चक्रपालगोत्रोद्भवस्य गंगा मधुसूदन रेड् नामधेयस्य धर्मपत्नी समेतस्य प्रेम भारती नामत्याः उज्ज्वलिकश्री नामधेयस्य सहकुटुम्बस्य वामनपालगोत्रोद्भवस्य सूर्यरेड् नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मण सूर्यरेड् नामधेयस्य लक्ष्मण रेड् नामधेयस्य सहकुटुम्बस्य सरडनान्दलगोत्रोद्भवस्य वेङ्कटरमण नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मीदेवी नामत्याः यशवन्तकुमार नामधेयस्य सुमन्तकुमार नामधेयस्य सहकुटुम्बस्य चरुकनोलगोत्रोद्भवस्य वेङ्कटरेड् नामधेयस्य धर्मपत्नी समेतस्य अनुषा नामत्याः वेङ्कटकृष्णारेड् नामधेयस्य जशवन्त रेड् नामधेयस्य सहकुटुम्बस्य मैत्रेयसगोत्रोद्भवस्य शिवरामकृष्ण नामधेयस्य धर्मपत्नी समेतस्य शशिरेख नामत्याः लिखिल नामधेयस्य रोहित नामधेयस्य सहकुटुम्बस्य गौतमस्य गोत्रोद्भवस्य साईनाथ नामधेयस्य धर्मपत्नी समेतस्य अरुणा नामत्याः साई चरण नामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य जगन्नाथ नामधेयस्य धर्मपत्नी समेतस्य अरुणा अनसूय नामत्याः पवन नामधेयस्य अभिलाष नामधेयस्य समीर नामधेयस्य सहकुटुम्बस्य सोण्टिगोत्रोद्भवस्य सुधाकर नामधेयस्य धर्मपत्नी समेतस्य पद्मावति नामत्याः नागेन्द्र नामधेयस्य शिवपार्वती नामधेयस्य चेतर नामधेयस्य श्रीनिवास नामधेयस्य सहकुटुम्बस्य मुदनोलगोत्रोद्भवस्य लक्ष्मीनारायण नामधेयस्य धर्मपत्नी समेतस्य साई शरण्य नामधेयस्य सहकुटुम्बस्य। भारद्वाजगोत्रोद्भवस्य वेङ्कटप्रसादनामधेयस्य धर्मपत्नी समेतस्य सन्ध्यानामत्याः वरुणनामधेयस्य ऋषितनामधेयस्य सहकुटुम्बस्य मुल्लट्लगोत्रोद्भवस्य कृष्णारावनामधेयस्य धर्मपत्नी समेतस्य सीतारामतुलसिंहनामधेयस्य सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य नागाञ्जनेय वरप्रसादनामधेयस्य धर्मपत्नी समेतस्य ललिताकुमारनामत्याः षण्मुखनामधेयस्य श्रीनिवासनामधेयस्य काश्यपनामधेयस्य दीप्तिनामधेयस्य अगस्त्य वेदनामधेयस्य सहकुटुम्बस्य कामोल्लगोत्रोद्भवस्य पोत्रेड्डी कृष्ण चैतन्यरेड्नामधेयस्य धर्मपत्नी समेतस्य लोक्यश्रीनामधेयस्य मयन् श्रीकृष्णारेड्नामधेयस्य वेङ्कटसुब्बारेड्नामधेयस्य प्रमीलनामत्याः महेन्द्रारेड्नामधेयस्य सहकुटुम्बस्य इनुकुलगोत्रोद्भवस्य कस्तूरिनामधेयस्य राहुलबाबुनामधेयस्य सहकुटुम्बस्य कानुकुलगोत्रोद्भवस्य नागमणिनामधेयस्य सत्यनारायणरेड्नामधेयस्य राजेश्वरेड्नामधेयस्य नागरत्नामधेयस्य सहकुटुम्बस्य कुडिविल्लगोत्रोद्भवस्य ब्रह्मानन्दरेड्नामधेयस्य नागरत्नमनामधेयस्य अशोककुमारेड्नामधेयस्य जयप्रियाङ्करेड्नामधेयस्य ईशान् अद्वैतरेड्नामधेयस्य सहकुटुम्बस्य पालाद्रिगोत्रोद्भवस्य श्रीनिवासनामधेयस्य धर्मपत्नी समेतस्य शिवलीलनामत्याः श्रीहर्षनामधेयस्य रेश्मानामधेयस्य साई मुकेशनामधेयस्य सहकुटुम्बस्य केशवमहर्षिगोत्रोद्भवस्य वेणुगोपालनामधेयस्य धर्मपत्नी समेतस्य श्रीवारिनामत्याः त्रणयन् आश्रितनामधेयस्य कृष्णमूर्तिनामधेयस्य सहकुटुम्बस्य पसुनोटिगोत्रोद्भवस्य श्रीनाथनामधेयस्य कीर्तिनामधेयस्य रियाश्रीतिनामधेयस्य देव अद्वैतनामधेयस्य सहकुटुम्बस्य मोसल्लगोत्रोद्भवस्य लक्ष्मारेड्नामधेयस्य शिवनागेन्द्रनामधेयस्य प्रशान्तरेड्नामधेयस्य पावरिनामधेयस्य मयांशिनामधेयस्य मेधांशनामधेयस्य सहकुटुम्बस्य हंसबादगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य श्रीदेवीनामधेयस्य मानसनामधेयस्य पुनीतनामधेयस्य सहकुटुम्बस्य अनन्तकुलगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य वेङ्कटलक्ष्मणनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य सर्वभास्करनामधेयस्य निर्मलनामधेयस्य तनोसिंहरायल्नामधेयस्य यशस्विनामधेयस्य सहकुटुम्बस्य वरिकोटिगोत्रोद्भवस्य नागेश्वररावनामधेयस्य ऐश्वर्यमनामधेयस्य सुरेश नरेशनामधेयस्य लावण्यनामधेयस्य नागमन्वितनामधेयस्य सहकुटुम्बस्य सिरिसिट्लगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नी समेतस्य नागलक्ष्मीदेवीनामधेयस्य सहकुटुम्बस्य। शान्तिऋषिगोत्रोद्भवस्य मधुसूदनरावनामधेयस्य धर्मपत्नी समेतस्य सुनीता सायिनामधेयस्य दिनेशनामधेयस्य नितीशनामधेयस्य सहकुटुम्बस्य सूर्यकलगोत्रोद्भवस्य अमरीशनामधेयस्य धर्मपत्नी समेतस्य शिवसन्तोषिनामत्याः कार्तिकेयनामधेयस्य जय अमृतनामधेयस्य सहकुटुम्बस्य उभयमन्यकुलगोत्रोद्भवस्य सुब्बहरिनाथनामधेयस्य धर्मपत्नी समेतस्य उमापार्वतीनामधेयस्य रामाञ्जनेयनामधेयस्य रम्यानामधेयस्य सहकुटुम्बस्य नानूलगोत्रोद्भवस्य ज्योतिरेड्नामधेयस्य राजेश्वरमनामत्याः सुरेशकुमारेड्नामधेयस्य प्रतिभानामधेयस्य सहकुटुम्बस्य गुरुगुणोलगोत्रोद्भवस्य अनन्तरायणामधेयस्य धर्मपत्नी समेतस्य वेङ्कटसुब्बम्मनामधेयस्य बालय्यनामधेयस्य सञ्जीव किशोरनामधेयस्य अञ्जलिनामधेयस्य सञ्जीव अक्षतनामधेयस्य सञ्जीव आध्यक्षनामधेयस्य सहकुटुम्बस्य काश्यपसगोत्रोद्भवस्य वेङ्कटसुब्बारावनामधेयस्य धर्मपत्नी समेतस्य सावित्रिनामत्याः सहकुटुम्बस्य पालौकुलगोत्रोद्भवस्य रवीन्द्ररेड्नामधेयस्य धर्मपत्नी समेतस्य रमादेवीनामत्याः हितेशरेड्नामधेयस्य सहकुटुम्बस्य काशीगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्नी समेतस्य कामाक्षमनामधेयस्य नरेशनामधेयस्य चन्द्रकलनामधेयस्य कीर्तननामधेयस्य निखिलेश्वरनामधेयस्य सहकुटुम्बस्य श्रीलकुलगोत्रोद्भवस्य हरिकिशोरनामधेयस्य हरिकिशोरकुमारनामधेयस्य धर्मपत्नी समेतस्य भार्गवीनामत्याः सायिनामधेयस्य अनिरुद्धनामधेयस्य सहकुटुम्बस्य श्रीलकुलगोत्रोद्भवस्य जानकमनामधेयस्य भारतीनामधेयस्य ऐश्वर्यनामधेयस्य शरच्चन्द्रनामधेयस्य राहुलनामधेयस्य सहकुटुम्बस्य चलमुकुरिगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य धर्मपत्नी समेतस्य सरस्वतीनामत्याः धरणिकुमारनामधेयस्य पवनकुमारनामधेयस्य जश्वन्तनामधेयस्य सहकुटुम्बस्य मण्डलवारिगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी समेतस्य शैलजनामत्याः काव्यश्रीनामधेयस्य तेजस्वीनामधेयस्य लिङ्गेश्वरनामधेयस्य सहकुटुम्बस्य नल्लबोतुलगोत्रोद्भवस्य वेङ्कटचलपतिनामधेयस्य लक्ष्मीदेवीनामधेयस्य रमणनामधेयस्य सुजातनामधेयस्य जतिन्नामधेयस्य जश्विक्नामधेयस्य सहकुटुम्बस्य पमिडिपल्लगोत्रोद्भवस्य सुधाकरेड्नामधेयस्य धर्मपत्नी समेतस्य श्रीलक्ष्मीनामत्याः धीरजरेड्नामधेयस्य देवत्तरेड्नामधेयस्य सहकुटुम्बस्य। भोगमल्लगोत्रोद्भवस्य गोपालनामधेयस्य धर्मपत्नीसमेतस्य मल्लम्मनामत्याः रमेश नामधेयस्य सुनीतम्म नामधेयस्य महेश नामधेयस्य मनिता नामधेयस्य अंजलि नामधेयस्य मनोहर नायुडु नामधेयस्य पेद्द शाकारं नामधेयस्य पुलीन्द्र नायुडु नामधेयस्य चिन्ना नामधेयस्य सहकुटुम्बस्य पंड्लगोत्रोद्भवस्य श्रीनिवास रेड्डी नामधेयस्य धर्मपत्नी समेतस्य परमेश्वरम्म नामत्याः वेंकटलक्ष्मी वेंकट मल्लिकार्जुन रेड्डी नामधेयस्य रमादेवी नामधेयस्य श्रीवैष्णवी नामधेयस्य साई वेण्णल नामधेयस्य सहकुटुम्बस्य बलिशेट्ल गोत्रोद्भवस्य वेंकट सुरेश बाबु नामधेयस्य धर्मपत्नी समेतस्य इंदिरम्म नामत्याः सहकुटुम्बस्य सिविल्ल गोत्रोद्भवस्य संजीव रेड्डी नामधेयस्य तुलसिम्म नामधेयस्य सहकुटुम्बस्य येनुगुल गोत्रोद्भवस्य सिंगारेड्डी नामधेयस्य धर्मपत्नी समेतस्य लक्ष्मी अपर नामधेयस्य सहकुटुम्बस्य बिलगनोल गोत्रोद्भवस्य बिलगनोल गोत्रोद्भवस्य भास्कर रेड्डी नामधेयस्य धर्मपत्नी समेतस्य वेंकट लक्ष्मम्म नामधेयस्य सुरेंद्रनाथ रेड्डी नामधेयस्य सहकुटुम्बस्य येनुगुल गोत्रोद्भवस्य वेंकटराम रेड्डी नामधेयस्य धर्मपत्नी समेतस्य कलावतम्म नामत्याः सहकुटुम्बस्य येनुगुल गोत्रोद्भवस्य दस्तगिरी रेड्डी नामधेयस्य धर्मपत्नी समेतस्य श्वेता नामत्याः कोंडा रेड्डी नामधेयस्य आकांक्ष नामधेयस्य सहकुटुम्बस्य सिद्धय्य गारि गोत्रोद्भवस्य मौलारि नामधेयस्य धर्मपत्नी समेतस्य दस्तगिरम्म नामत्याः नडिपि मौलारि नामधेयस्य जमाल बी नामधेयस्य पेद्द मौलारि नामधेयस्य चिन्न मौलारि नामधेयस्य मौनिक नामधेयस्य सहकुटुम्बस्य आत्रेयस गोत्रोद्भवस्य मल्लिकार्जुनराव नामधेयस्य धर्मपत्नी समेतस्य सुवर्णम नामत्याः सहकुटुम्बस्य पेपर्ल गोत्रोद्भवस्य प्रभाकर रेड्डी नामधेयस्य धर्मपत्नी समेतस्य शिरीष नामत्याः राहुल साईनाथ रेड्डी नामधेयस्य राकेश साईनाथ रेड्डी नामधेयस्य सहकुटुम्बस्य यनकल गोत्रोद्भवस्य आंजनेय गुप्ता नामधेयस्य उमादेवी नामधेयस्य सहकुटुम्बस्य सोमशेखर गुप्ता नामधेयस्य साई गुप्ता नामधेयस्य उमेश गुप्ता नामधेयस्य मुकेश गुप्ता नामधेयस्य सहकुटुम्बस्य कौण्यस्य गोत्रोद्भवस्य पूर्णचंद्र प्रभाकरराव नामधेयस्य धर्मपत्नी समेतस्य नागकुमार नामत्याः किशोर नामधेयस्य नागिर नामधेयस्य साई सान्वी नामधेयस्य साई अमन नामधेयस्य सहकुटुम्बस्य श्रीवत्स गोत्रोद्भवस्य आदिनारायणराव नामधेयस्य धर्मपत्नी समेतस्य माधुरी देवी नामत्याः अपर नामधेयस्य सहकुटुम्बस्य भारद्वाज गोत्रोद्भवस्य कल्याण चक्रवर्ती नामधेयस्य धर्मपत्नी समेतस्य जानकी देवी नामत्याः अन्या नामधेयस्य अवनि नामधेयस्य सहकुटुम्बस्य भारद्वाज गोत्रोद्भवस्य शिवप्रसाद राव नामधेयस्य धर्मपत्नी समेतस्य अनन्तलक्ष्मी नामधेयस्य सहकुटुम्बस्य काशपस गोत्रोद्भवस्य प्रकाशं शर्म नामधेयस्य धर्मपत्नी समेतस्य स्वरूप नामत्याः लक्ष्मी चरण नामधेयस्य भव्य मालिक नामधेयस्य सहकुटुम्बस्य काश्यपस गोत्रोद्भवस्य हेमलत नामधेयस्य अमरनाथ नामधेयस्य बरबरांबिक नामधेयस्य आदित्यवर्धन नामधेयस्य सहकुटुम्बस्य ऊतकोल्ल गोत्रोद्भवस्य जयसिंहारेड्डी नामधेयस्य धर्मपत्नी समेतस्य संजय सुधा नामधेयस्य ऋषिकेश्वर रेड्डी नामधेयस्य दिव्य साई नामधेयस्य संजय रेड्डी नामधेयस्य सहकुटुम्बस्य कौंडिन्यस गोत्रोद्भवस्य श्री हरे कृष्ण नामधेयस्य धर्मपत्नी समेतस्य पद्मावती नामत्याः श्री कौंडिन्य नामधेयस्य सौजन्य नामधेयस्य श्री वेंकट नाग कल्याण राम नामधेयस्य सहकुटुम्बस्य इलकुल गोत्रोद्भवस्य नागेश्वर नामधेयस्य धर्मपत्नी समेतस्य गीतांजलि नामधेयस्य सहकुटुम्बस्य मोरिमूल गोत्रोद्भवस्य वेंकट रंगारेड्डी नामधेयस्य धर्मपत्नी समेतस्य पद्मावती नामत्याः चिद्विलास रेड्डी नामधेयस्य सहकुटुम्बस्य इनकुल गोत्रोद्भवस्य लक्ष्मी नारायण रेड्डी नामधेयस्य धर्मपत्नी समेतस्य रामलक्ष्मण नामधेयस्य राजेश्वर रेड्डी नामधेयस्य ललित नामत्याः ऋत्विक सिंहा रेड्डी नामधेयस्य निशित सिंहा रेड्डी नामधेयस्य निशित रेड्डी नामधेयस्य वेंकटलक्ष्मण नामधेयस्य सहकुटुम्बस्य ऊतकुलगोत्रोद्भवस्य वेंकटरेड्डी नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मी नामत्याः दिनेश रेड्डी नामधेयस्य हर्षवर्धन रेड्डी नामधेयस्य सरस्वती नामधेयस्य सहकुटुम्बस्य नाविल्लगोत्रोद्भवस्य मोहन राव नामधेयस्य धर्मपत्नी समेतस्य गुप्तवारि नामत्याः चाणक्यगुप्त नामधेयस्य वेंकटरमण नामधेयस्य सहकुटुम्बस्य रुद्रमणि गोत्रोद्भवस्य वीरेश नामधेयस्य धर्मपत्नी समेतस्य शशिकला नामधेयस्य वैष्णवी नामधेयस्य श्रावणतेज नामधेयस्य सहकुटुम्बस्य ऐनोल गोत्रोद्भवस्य रामसुब्बारेड्डी नामधेयस्य धर्मपत्नी समेतस्य विजयम्म नामत्याः सुमन रेड्डी नामधेयस्य राज्यलक्ष्मी नामधेयस्य मनोहर रेड्डी नामधेयस्य महदेव रेड्डी नामधेयस्य सहकुटुम्बस्य पापाल गोत्रोद्भवस्य विनीत राम नामधेयस्य सहकुटुम्बस्य पैडिपाल गोत्रोद्भवस्य सीताराम नामधेयस्य धर्मपत्नी समेतस्य वाणी नामत्याः सहकुटुम्बस्य चट्टपाल गोत्रोद्भवस्य माधवराव नामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य नरेश गुप्ता नामधेयस्य धर्मपत्नी समेतस्य संध्या नामत्याः देवेन्द्र गुप्ता नामधेयस्य सहकुटुम्बस्य वेलगपुलगोत्रोद्भवस्य कृष्ण चैतन्य रेड्डी नामधेयस्य धर्मपत्नी समेतस्य प्रत्यूष नामधेयस्य सहकुटुम्बस्य। वेपनोलगोत्रोद्भवस्य धनञ्जयरेड्नामधेयस्य धर्मपत्नीसमेतस्य शारदा नामत्याः पवनकुमारेड्नामधेयस्य भावननामधेयस्य रेवन्तकुमारेड्नामधेयस्य सहकुटुम्बस्य मण्डलगोत्रोद्भवस्य वेङ्कटमुनिनामधेयस्य हर्षानामधेयस्य सुधीर्नामधेयस्य मञ्जुलनामधेयस्य सहकुटुम्बस्य बिभ्रा ऋषिगोत्रोद्भवस्य वेणुगोपालनामधेयस्य धर्मपत्नीसमेतस्य शैलजनामत्याः क्रान्तिकिरण्नामधेयस्य शशाङ्कनामधेयस्य सहकुटुम्बस्य पालगोत्रोद्भवस्य मनोहरनामधेयस्य धर्मपत्नीसमेतस्य पल्लवीनामत्याः ज्ञानकेशविनामधेयस्य उज्जितनामधेयस्य रमादेवीनामधेयस्य वेङ्कटरमणानामधेयस्य सहकुटुम्बस्य वेणुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य धर्मपत्नीसमेतस्य कल्याणिनामत्याः ध्यानसायिनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य नागभूषणं नामधेयस्य धर्मपत्नीसमेतस्य शैलजनामत्याः नागगायत्रनामधेयस्य पावरिनामधेयस्य सहकुटुम्बस्य वरदतु महर्षिगोत्रोद्भवस्य राममोहनराव नामधेयस्य धर्मपत्नीसमेतस्य चौडेश्वरनामत्याः रामकृष्णचैतन्यनामधेयस्य ज्योत्स्नादेवीनामधेयस्य साई दीपक्नामधेयस्य लावण्यनामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य राघवसिद्धार्थनामधेयस्य धर्मपत्नीसमेतस्य श्राव्यानामत्याः सहकुटुम्बस्य चन्द्रमहार्षिगोत्रोद्भवस्य वाणिश्रीनामधेयस्य आदित्यनामधेयस्य सहकुटुम्बस्य नानोलगोत्रोद्भवस्य कोप्पुलशिवनागिरेड्नामधेयस्य धर्मपत्नीसमेतस्य प्रमीलारेड्नामधेयस्य गर्भजातस्य नागेन्द्रनाथरेड्नामधेयस्य धर्मपत्नीसमेतस्य हिमजानामत्याः गर्भजाताय नागत्रिशूलरेड्नामधेयस्य सहकुटुम्बस्य कुक्कटगोत्रोद्भवस्य नागिरेड्नामधेयस्य धर्मपत्नीसमेतस्य कवितानामत्याः गर्भजातस्य हित्रिकनामधेयस्य चिन्मयिनामधेयस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य धर्मपत्नीसमेतस्य पावनीनामत्याः साई प्रतापनामधेयस्य साई निशान्तनामधेयस्य सहकुटुम्बस्य आत्रेयसगोत्रोद्भवस्य सीतारामराजनामधेयस्य धर्मपत्नीसमेतस्य याविनिनामत्याः ललिताम्बनामधेयस्य श्रीलक्ष्मीगणेशनामधेयस्य पृथ्वीराजनामधेयस्य रामकोटम्मनामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य वेङ्कटरमणनामधेयस्य धनलक्ष्मीनामधेयस्य वराह वेङ्कटरमेशनामधेयस्य यशोधनामधेयस्य सहकुटुम्बस्य मुद्दुटुङ्गरगोत्रोद्भवस्य नरसिंहारेड्नामधेयस्य श्रीनिधिनामधेयस्य विलोहितरेड्नामधेयस्य सहकुटुम्बस्य शनिशट्लगोत्रोद्भवस्य करुणाकरनामधेयस्य धर्मपत्नीसमेतस्य सन्तोषिनामत्याः वैष्णविनामधेयस्य विनायकनामधेयस्य सहकुटुम्बस्य धनञ्जयगोत्रोद्भवस्य सुब्रह्मण्यशर्मनामधेयस्य धर्मपत्नीसमेतस्य अनुराधनामत्याः सहकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य वाणिराजुनामधेयस्य धर्मपत्नीसमेतस्य अनुरागनामधेयस्य सहकुटुम्बस्य परुकोटिगोत्रोद्भवस्य नागराजुनामधेयस्य दिनेशनामधेयस्य सहकुटुम्बस्य उभयमन्यकुलगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्नीसमेतस्य सत्यप्रियनामत्याः शिवचरणामधेयस्य सुब्रह्मण्यनामधेयस्य सहकुटुम्बस्य जम्मि आवलगोत्रोद्भवस्य जयन्तरेड्नामधेयस्य धर्मपत्नीसमेतस्य हरितानामत्याः शिखरनामधेयस्य मोक्षानामधेयस्य सहकुटुम्बस्य पूजनीडुगोत्रोद्भवस्य नागमल्लेश्वरानामधेयस्य धर्मपत्नीसमेतस्य पद्मजनामत्याः दिनेश वेङ्कटनामधेयस्य काव्यश्री सायिनामधेयस्य सहकुटुम्बस्य गुरजालगोत्रोद्भवस्य मार्केशनामधेयस्य धर्मपत्नीसमेतस्य सुजनानामत्याः साई श्रीनिधिनामधेयस्य वेङ्कटलक्ष्मणामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य हैप्पी मोबैल्स् प्राइवेट लिमिटेड् व्यापार संस्थायां कमण्डल महर्षिगोत्रोद्भवस्य नरेशनामधेयस्य धर्मपत्नीसमेतस्य तेजश्रीनामधेयस्य षड्गुणश्रीवल्लिनामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य श्रीकान्तनामधेयस्य धर्मपत्नीसमेतस्य शिवगोत्रोद्भवस्य श्रीकान्तनामधेयस्य वेङ्कटरत्ननामधेयस्य सारसनामधेयस्य सुहान्नामधेयस्य सहकुटुम्बस्य गुलिकेश्वरगोत्रोद्भवस्य कृष्णमूर्तिनामधेयस्य धर्मपत्नीसमेतस्य निर्मलनामत्याः सागरनामधेयस्य मेघरनामधेयस्य सहकुटुम्बस्य कौण्डिन्यसगोत्रोद्भवस्य चन्द्रमौलीश्वरशर्मनामधेयस्य धर्मपत्नीसमेतस्य लक्ष्मीप्रसन्नामत्याः पावनिनामधेयस्य यशवन्तनामधेयस्य सहकुटुम्बस्य गण्टलगोत्रोद्भवस्य नारायणनामधेयस्य धर्मपत्नीसमेतस्य जयलक्ष्मीनामत्याः वेणुगोपालनामधेयस्य रमेशनामधेयस्य सन्ध्यानामधेयस्य कृष्णकुमारनामधेयस्य सहकुटुम्बस्य शिवगोत्रोद्भवस्य नागभूषणं नामधेयस्य धर्मपत्नीसमेतस्य नागमनामत्याः नागतेजनामधेयस्य सहकुटुम्बस्य काशीमण्डलगोत्रोद्भवस्य भास्करगौडनामधेयस्य धर्मपत्नीसमेतस्य लक्ष्मीदेवीनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य सत्यनारायणनामधेयस्य धर्मपत्नीसमेतस्य सुमित्रमनामत्याः साई कृष्णनामधेयस्य पूजितनामधेयस्य सहकुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य मल्लिकार्जुननामधेयस्य धर्मपत्नीसमेतस्य जयम्मनामत्याः मुरलीकृष्णनामधेयस्य श्रीवाणिनामत्याः भुवनेश्वरनामत्याः भरणीनामत्याः सहकुटुम्बस्य। अच्युतगोत्रोद्भवस्य सुरेश नामधेयस्य धर्मपत्नी समेतस्य विजयलक्ष्मीनामत्याः साई कल्याण नामधेयस्य हर्षित नामधेयस्य गंगारम नामधेयस्य चंद्रम नामधेयस्य सहकुटुम्बस्य भारद्वाजगोत्रोद्भवस्य सिद्धेश्वर शर्मनामधेयस्य धर्मपत्नी समेतस्य वनजाक्षिनामत्याः श्री त्रिवेणीश्वर नामधेयस्य वेदि सुचरित नामधेयस्य सहकुटुम्बस्य श्रीवत्सगोत्रोद्भवस्य वेंकट रविकुमार नामधेयस्य धर्मपत्नी समेतस्य माधवी नामत्याः रमण आदित्य नामधेयस्य श्रावणि नामधेयस्य सहकुटुम्बस्य पैडिपालगोत्रोद्भवस्य श्रीगिरि वेंकट प्रसाद नामधेयस्य धर्मपत्नी समेतस्य विजयश्रीनामत्याः श्रीप्रिया नामधेयस्य रेणुश्री नामधेयस्य रेयान्स नामधेयस्य सहकुटुम्बस्य कौण्डिन्यगोत्रोद्भवस्य प्रसाद नामधेयस्य धर्मपत्नी समेतस्य निवेदित नामत्याः आदित्य नामधेयस्य सहकुटुम्बस्य वासं गोत्रोद्भवस्य नागराज नामधेयस्य धर्मपत्नी समेतस्य सुशीलम नामत्याः शिरीष नामधेयस्य नागवेणी नामधेयस्य विश्वनाथ गौड नामधेयस्य सहकुटुम्बानां संपूर्ण क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं निरन्तरं धर्मार्थकाम्यमोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं धनकनकवस्तुवान समृद्धिद्वार श्री गंगा कामेश्वरी सहित महानंदीश्वर स्वामी परिपूर्णतानुग्रह सिद्ध्यर्थेन कार्तीकमास पुण्यसमये यजमानस्य सहकुटुम्बानां अष्टैश्वर्यप्राप्त्यर्थं श्री गंगा कामेश्वरी सहित महानंदीश्वर स्वामी प्रीत्यर्थं कार्तीकमास पुण्यसमये यदाशक्तिपूर्वक प्रातःकाल रुद्राभिषेक पूजाञ्च करिष्ये।